श्रीगुरुं सच्चिदानन्दं भावातीतं विभाव्य च तन्निदर्शितमार्गेण ध्यानमग्नो भवेत् सुधीः। परात्परतरं ध्यायेत् शुद्धस्फटिकसन्निभं हृदयाकाशमध्यस्थं स्वाङ्गुष्ठपरिमाणकम्। अङ्गुष्ठमात्रं पुरुषं ध्यायत चिन्मयं हृदि तत्र स्फुरति यो भावः शृणु तत्कथयामि ते। विरजं परमाकाशं ध्रुवमानन्दमव्ययम् अगोचरं तथा गम्यं नामरूपविवर्जितम्। तदहं ब्रह्म कैवल्यम् इति बोध प्रजायते यथा निजस्वभावेन केयूरकटकादयः सुवर्णत्वेन तिष्ठन्ति तदाहं ब्रह्म शाश्वतम्। एवं ध्यायन् परं ब्रह्म स्थातव्यं यत्र कुत्रचित् कीटो भृङ्ग इव ध्यानात् ब्रह्मैव भवति स्वयं। यदृच्छया चोपपन्नं ह्यल्पं बहुलमेव वा निरागेणैव भुञ्जीत अभ्याससमये मुदा। एकमेवाद्वितीयोऽहं गुरुवाक्यात् सुनिश्चितम् एवमभ्यसतो नित्यं न सेव्यं वै वनान्तरम्। अभ्यासान्निमिषेणैव समाधिमधिगच्छति जन्मकोटिकृतं पापं तत्क्षणादेव नश्यति। न तत्सुखं सुरेन्द्रस्य न सुखं चक्रवर्तिनां यत्सुखं वीतरागस्य सदा सन्तुष्टचेतसः। रसं ब्रह्म पिबेद्यश्च तृप्तो ह्यः परमात्मनि इन्द्रं च मनुतेरं कं नृपाणां तत्र का कथा। देशपूतो जनापूताः तादृशो यत्र तिष्ठति तत्कटाक्षोदसंसर्गः परस्मै श्रेयसेऽप्यलम्। देहि ब्रह्म भवेदेवं प्रसादाध्यानतो गुरोः नराणां च फलप्राप्तो भक्तिरेव हि कारणम्। मुक्तस्य लक्षणं देवी तवाग्रे कथितं मया गुरुभक्तिस्तदा ध्यानं सकलं तव कीर्तितं। गुरुगीताति गुह्येयं मयास्ति कथिता शुभा श्रीगुरुं चिन्मयं ध्यायन् यामहं कलये सदा। गुरुगीतामिमां देवी शुद्धतत्त्वं मयोदितं गुरुं मां ध्यायति प्रेम्णा हृदि नित्यं विभावये। इयं चेद्भक्तिभावेन पठ्यते श्रूयते अथवा लिख्यते दीयते पुंभिः भवेद्भवविनाशिनी अनन्तफलमाप्नोति गुरुगीता जपेन तु। अन्याश्च विविधा मन्त्राः कलां नार्हन्ति षोडशीं सर्वपापप्रशमने सर्वसङ्कटनाशिनी सर्वसिद्धिकरी चेयं सर्वलोकवशङ्करी दुःस्वप्ननाशिनी चेयं सुस्वप्नफलदायिनी रिपूणां स्तम्भिनी गीता वाचस्पत्यप्रदायिनी कामिनां कामधेनुश्च सर्वमङ्गलकारिणी चिन्तामणि चिन्तितस्य श्लोके श्लोके च सिद्धिदा मोक्षकामो जपे नित्यं मोक्षश्रियमवाप्नुयात् पुत्रकामो लभेत् पुत्रान् श्रीकामाश्चामितां श्रियं। त्रिवारपठनात् सद्यः कारागाराद् विमुच्यते नित्यपाठाद् भवेच्च स्त्री
पुत्रिणी सुभगा चिरम् अकामत स्त्रीविधवा जपेन्मोक्षमवाप्नुयात् अवैधव्यं सकामा चेत् लभते चान्यजन्मनि जपेश्चक्तश्च सौरश्च गानापत्यश्च वैष्णवः शैवश्च सिद्धिदामेतां सर्वदेवस्वरूपिणीं तीर्थे बिल्वतरोर्मूले वटमूले सरित्तटे देवालये च गोष्ठे च मठे बृन्दावने तथा पवित्रे निर्मले स्थाने जप शीघ्रफलप्रदः।